वृक्षाय स्तपतये वृक्षाणां पतये नमो नमो मंत्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वायवस्कुर्वाय औषधीनां पतये नमो नमो उच्छेर्घोषाय क्रन्दयते बद्धीनां पतये नमो नमो कृष्णवेताय धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधना व्याधिनीनां पतये नमो नमो निशिङ्गिणे सेनानां पतये नमो नमो निशङ्गनयुधमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो विचेरविकारुणाय च नमः सिंहाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्ध्रे च हरीयसे च नमो वृक्षेभ्यो वरिगेशेभ्यो नमस्ताराय नमः संभवे च मयोभवे च नमः शंकराय च महेश्वराय च नमः शिवाय